ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमतिं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तद्दावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः शुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्यत्पराभ्यामपरिकलनतो निर्मलं तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छद्वाद्यदच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावळि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भव खेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नोच्छेज्जीवाः कतौ वा मधुरतरमिदं त्वत्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरसुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्तान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्थौ निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्ते शक्रवाटी द्रुममभिलषति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम्
त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा राम एवेत्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्कराद्रीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तत्त्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनन्नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्फर्दिकिरीटमूर्ध्वतिलकप्रोद्भासि पालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्रं भजेः केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितश्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरत सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञगप्रेम स्थैर्यमदाय चापलबलच्चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसा रसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञतावसुधा निष्यन्तसन्दोहनं त्वद्रूपं चिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतभास्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्वृषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणं यत्कर्मयोगाभिधं
तद्दूरेऽस्त्यफलै यदौपनिषदज्ञानपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसि श्रेयसी अत्यायासकराणि कर्मपटलान् आश्चर्यनिर्यन्मलाः बोधे भक्तिपथे तवाप्युचिततामायान्ति किं तावथा क्लिष्ट्वा तर्कपथे परन्तव वपुः ब्रह्माख्यमन्ये पुनः चिद्धार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ती विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेमप्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् कदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायं कुहचन विवस्यामि विजने कृपाते जाता चेत् किमिव नहि लभ्यन्तनुभृतां मदीयक्लेशौगप्रशमनदशा नाम कियती न के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौ खन्न खलु हृदि सन्देहकणिकाम् न चेद्व्यासस्योक्तिस्तव च वचनौ नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् किल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थयमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते
प्रभूतादिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्येन किमिदम् अकीर्तिस्ते मां भूद्वरदगदभारं प्रशमयन् भवद्भक्तोत्तं संझटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावमुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तन्नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषि प्रयत्नतः धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतामुद्वहेम भवदाङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वधाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्बलोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयै उन्नयत्यज शुषुम्नयाशनैः लिङ्गदेहमपि सत्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीर्तुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते
आस्थितोत्थमहरालये यदा शेषवक्त्रदहनोष्मणाद्धते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वाम् तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एव मुक्तताम् स्वेच्छया खलु परा विमुच्यते संविभिद्य संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलहद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवत्कुणोदयन् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवहा विश्वञ्च कार्यौ विभो चिल्लीलारमयि मतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिभो प्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमह्यमद्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधथा मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मनाम् देवानिन्द्रियमानिनो कृतदिशा वार्तार्कपाश्यश्विनः
वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मास बुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वं सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामशांसात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्भलात् शब्दाद्व्योमततः समर्जितविभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोत्थ चरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादादाद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नो शेकुर्भुवनाण्डमण्डित भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगणस्तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यधाः अण्डं खलु पूर्वसृष्टिसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठमं दशकम् विराट्देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते कुल्फद्वयं खलु महातलमद्भुतात्मन् झङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं च जगनमम्भरमङ्घनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निभत्तवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि गणास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसो सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलौ तव युगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोतरोष्ठौ तारागणाश्च दशनाशमद शमनश्च दंष्ट्रा
मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगौ युगन्तव धर्मदेवः पृष्टं त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलौ मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहू चारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैला नाड्यः सरित्समुदयस्तरवश्चरोम जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराड्देहस्य जगदात्मत्ववर्णनं नाम षष्ठमं दशकं समाप्तम् षष्ठं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्दशात्मजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्ववाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत् त्वं जगतां पत्ते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमो मेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसात्त्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामावत श्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राज्यद्विमानालयाः भक्तिप्राप्त तथा विदोन्नतपदाः दीव्यन्ति दिव्या जनाः तत्ते धाम
सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवन्तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कटकाद्याकल्पदीप्राकृतिः कृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशव हर्षावेशव वंशदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतन्त्वां भजे आतम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणी अथ अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्प जनुषाञ्च परायुषन्तु सुप्तप्रबोधनसमास्तितादापि सृष्टिः पञ्चाशदब्धमधुना
रूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्झठरं समीयुः तदे तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिप्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् तत्स्वदी ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुहकुड्मलन्ते कलेबरात्तोयपथे प्ररूढं बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिद्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकम् जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्रिविधमम्बुजा उदितमित्यानालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर् चतुर्वदनकामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विविधमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्
गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवधनुग्रहैक भवधनु भवधनुग्रैकाग्रही शतेन परिवत्सरै दृढसमाधिबन्धो लसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजग भोगभागाश्रयम् किरीट मकुटोल्लसत्कटकहार केयूरयुं मणिस्फुरति मेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्ल गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणबंहिमा पाहि मां लभस्य भुवनत्रयी रचनदक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेत् उदीर्य गिरमादधा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरानवाप्य च तपोबलं मतिबलं च पूर्वादिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बल विजृम्भितः पवनपाथसी पीतवान् तथैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्पभुवनत्रयी प्रववृते प्रजानिर्मितौ तथा विदकुम कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां कुरु दयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोत्थ भवत्प्रसादादम्बोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथातिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृहुर्न वाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत् यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतनो च विभिन्नरूपं रुद्रौ विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरौ त्वम्
रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गः सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजा सृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरिदात्मा तस्यातसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगजानगचतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् आप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैरनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरुतिताः मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरान् बाहुः आनन्दयस्तानभिराममूर्त्याम् प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगाधीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः
परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान् निजवासनान्धौ तयो हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्भाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयस्त्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजयशापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्ति वर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरवर्णनं च स्वायम्भुवो मनुरुतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्नाम् आस्थानसरो स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभू अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तादाद्यापि मज्जति मही किमहं करोमि इत्थन्त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणध्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तबालाधिरवाङ्मुख घोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्षा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वं दृष्ट्वा थ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटीर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधाः सलीलम्
अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूत घोरसलिलाज्जलधेरुधञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरवर्णनं चेति द्वादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद हिरण्याक्षं तावद्वरद भवधन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घारि परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुच्चैनन्दन्दनुजमपि निन्दन्स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्रापद् तरणिधरमुद्यन्तमुदकात् अहो आरण्योऽहं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयन्था मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटकटरवोत्कुष्टवियता प्रणालो कौस्तुक्यान्मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदागाथाद् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिः कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः कलध्रक्तो वक्त्रात् पददृशिभिक्लाकितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्धो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ शृगपि वदने चोदरैडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभोरो मो वीर्यौ वरदगलदेशप्युपसदः मुनीन्द्रैरित्यादि
तव न मुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्य स्वदिष्यन् स्वदिष् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम्। सुमनस्मृततावताङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्धमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्तामयुतं समासिषेवे गरुडोपरि कालमेघ गरुडोपरि कालमेघक्रमं विसलत् केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स मनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् समगात्कर्धममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य गर्दमोऽसौ भवदर्चननिवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् तदीया कामकृते कृते विमाने वनिताकुलं वनिताकुलसङ्कुलो नवात्मा व्यहरद् देवपथेषु देवहूत्या शतवर्षमतव्यतीतसोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायमथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितन् त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चदशं दशकम् कपिलोपदेशम् मतिरिह गुणसक्ता बन्धुकृत्येष्वसक्ता त्वमकृतपदुरुन्धे भक्तियोगस्तु सक्तिं महदनुगमला महदनुगमलभ्या भक्तिरेवात्र साध्या
कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदापि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगत गुणौघैः नाच्यते पुरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै निगादीः विमलमतिरुपातैरासनाद्यैरदम् आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वं देवहूत्यै निगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै निगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् बाललाली विशति हि गुणसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै निगादीः युवति जठरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः प्रौढयोल्लङ्घ्यद्बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै निगादीः पितृसर पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणोर्ध्वोपगामी मयि निहितमः कामं कर्म तूदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगसङ्घैः विमलमतिरथासो भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च तनयोत्तमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशजापकन्याः धर्मे त्रयोदश ददौ पितृस्वदाञ्च स्वाहां हविर्भुजि सतीं गिरिरेश त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ निहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम्
कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासबाझा बीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितः स्तुवना स्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान्त्वया च जुगुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनयारजोन्दः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धेष्वमर्धितमखः कृत्तशीर्षः देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गता भूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरक्षन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद् विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं निहतः स गतो निजाम्बां सोऽपि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वि च चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुञ्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत्य करुणार्द्रचेताः त्वद्रूपचिद्ररसनीलीनमतेः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायने त्वे तुष्टूषमानमवगम्य कपोलदेशे सम्पृष्टवानसिदरेण तथादरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः
सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्योचुषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वदनामृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुज्ञा शान्त्या प्रसन्नहृदयात् धनदादुपेदात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्वं वातालयाधिपनिरुन्धि समामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तदङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चिनेति त्वन्निन्दात् वचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दथोरुदण्डार्दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तान् निजधनुषा समामकर्षीः भूयस्थां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितच्चारुभोजने भाजनेषु अन्नादीन्यन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन्नारब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषः कृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वर्णौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वम् अधिरुपुमैक्षतास्त्वयं स्वं तद्दत्त्वं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव तत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तद्दादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते
नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशं दशकम्। पृथोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हि युवतौ शतधृतौ प्रचेतसो नाम सुचेतसुस्तान् अजीजनत् अजीजनत्क अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्या निरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन् सन्दद् सन्ददृशुर्मनोहरं तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्वस तमस् तमस्तवस्तवम् स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशदायुतं समाः भवत्सुखास्वादरसादमी रसादमीश्व्यान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवदात्मता ताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमाघाः पतगेन्द्रवाहन विराजिकचक्रादिवरायुधांशुभिः भुज विराजिचक्रादिवरायुधांशुभिर्भुजाभिरष्टाभिरुदन् बिरुदञ्चिताद्युतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराध्वरादधा भवद्विचित्तान्तपि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सारीं सुतोऽस्तु दक्षो ननु तच्छनाश्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्थल तत ततश्च ते भूतलरोधिनस्तरून् कृधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताद्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदस्त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ विंशतितमं दशकम्। ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निद्रराजादुदितो हि नाभिः त्वां दृष्ट्वा निष्टदमिष्टमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्ध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणस्थिरो दधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वं शतो भूर्षभाभिधानः अलोकसामान्यगुणः प्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या
तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतानमर्षात् ववर्षणास्मिन् न जनाभवर्षे यदा यदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मशतो प्रताशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैको त्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतोभ्योऽत मुनीन्द्रमध्ये विरक्तिभक्त्यान्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यं परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् निरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहानात्मरसाभिलीनः शयुवृतङ्गो मृगकाकचर्यान् चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनात् इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 20तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 21तमं दशकं जम्बूद्वीपादिषु भगवदुपासनप्रकारवर्णनम् मध्योद्भवे भुव इलावृतां निवर्ष्ये गौरीप्रदानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकधीश्वर संश्रये त्वम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले नीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येह्युदीचि खलु रम्यकनाम्नि वर्ष्ये तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकर्मठाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राङ्ग्रगृष्टघनपृष्ठघरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा
सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशना मणिवह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुद्धप्रकरैर्गृहैश्च पृच्छादिकेश्वय वेश्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुषायन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासनप्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुराचरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनर्दधौ भवन्नामयुतेर्सुतेरतिं समृत्युकाले यमराजकिङ्करान् भयङ्करान् स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वस् स्मृतिवासना बलाज्जुहाव नारायण नामकं सुतं दुराशयस्यापि तदान्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदा चतुर्भुजा मनोरमाः अमुञ्च सम्पाश्य निकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशामिति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहितावृतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यगौघान् महिमास्य तादृशः यथाग्निरेन्धासि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति रीतैस्याम्य भटैरपाश्रिते
भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवित तदा रसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूम सिक्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ट्या ततो दुहितुभिः सृजितः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयिदिन्द्रमाजौ देवत्वदीयमहिमा खलु खलु सर्वजेत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्शय सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा दोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितान् स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धिगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलि रथ सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरे सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स गिरिमाप्य सहस् महत्समाजे निःशङ्कमङ्क निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेक्ते निःसम्भ्रमस्त्वयि निःसम्भ्रमस्त्वयमयाचितशोपमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्या भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रपदोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे
दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतोपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।